श्रीशनिरक्षास्तवः। श्रीनारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनश्चरस्येमं चकारस्तवमुत्तमम्। ॐ अस्य श्री शनिस्तवराजस्य सिन्धुदीपर्षिः गायत्री छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे पाठे विनियोगः। शिरो मे भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु सिकीकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवृतकः पातु भुजो मे भयदोऽवतु शरीरमे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्ष्यामेतां पठे नित्यं शरीरनामा बलर्युतं सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनश्चरस्येमं चकारस्तवमुत्तमम्। ॐ अस्य श्री शनिस्तवराजस्य सिन्धुदीपर्षिः गायत्री छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे पाठे विनियोगः। शिरो मे भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु सिकीकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवृतकः पातु भुजो मे भयदोऽवतु शरीरमे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्ष्यामेतां पठे नित्यं शरीरनामा बलर्युतं सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनश्चरस्येमं चकारस्तवमुत्तमम्। ॐ अस्य श्री शनिस्तवराजस्य सिन्धुदीपर्षिः गायत्री छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे पाठे विनियोगः। शिरो मे भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु सिकीकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवृतकः पातु भुजो मे भयदोऽवतु शरीरमे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्ष्यामेतां पठे नित्यं शरीरनामा बलर्युतं सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनश्चरस्येमं चकारस्तवमुत्तमम्। ॐ अस्य श्री शनिस्तवराजस्य सिन्धुदीपर्षिः गायत्री छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे पाठे विनियोगः। शिरो मे भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु सिकीकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवृतकः पातु भुजो मे भयदोऽवतु शरीरमे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्ष्यामेतां पठे नित्यं शरीरनामा बलर्युतं सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः।
ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरश्येमं चकारस्तवमुत्तमम्। ॐ अस्य श्री शनि स्तवराजस्य सिन्धुदीपर्षिः गायत्री छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे पाठे विनियोगः। शिरो मे भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु सिकीकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवृतकः पातु भुजो मे भयदोऽवतु शरीरमे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्ष्यामेतां पठे नित्यं शरीरनामाबलैर्युतं सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरश्येमं चकारस्तवमुत्तमम्। ॐ अस्य श्री शनि स्तवराजस्य सिन्धुदीपर्षिः गायत्री छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे पाठे विनियोगः। शिरो मे भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु सिकीकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवृतकः पातु भुजो मे भयदोऽवतु शरीरमे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्ष्यामेतां पठे नित्यं शरीरनामाबलैर्युतं सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरश्येमं चकारस्तवमुत्तमम्। ॐ अस्य श्री शनि स्तवराजस्य सिन्धुदीपर्षिः गायत्री छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे पाठे विनियोगः। शिरो मे भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु सिकीकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवृतकः पातु भुजो मे भयदोऽवतु शरीरमे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्ष्यामेतां पठे नित्यं शरीरनामाबलैर्युतं सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरश्येमं चकारस्तवमुत्तमम्। ॐ अस्य श्री शनि स्तवराजस्य सिन्धुदीपर्षिः गायत्री छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे पाठे विनियोगः। शिरो मे भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु सिकीकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवृतकः पातु भुजो मे भयदोऽवतु शरीरमे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्ष्यामेतां पठे नित्यं शरीरनामाबलैर्युतं सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरश्येमं
चकारस्तवमुत्तमम्। ॐ अस्य श्री शनि स्तवराजस्य सिन्धोदीपर्षिः गायत्री छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे पाठे विनियोगः। शिरो मे भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु सिकी कंठ निभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवृतकः पातु भुजो मे भयदोऽवतु शरीरमे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्ष्यामेतां पठे नित्यं शरीरनामा बलर्युतं सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमम्। ॐ अस्य श्री शनि स्तवराजस्य सिन्धोदीपर्षिः गायत्री छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे पाठे विनियोगः। शिरो मे भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु सिकी कंठ निभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवृतकः पातु भुजो मे भयदोऽवतु शरीरमे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्ष्यामेतां पठे नित्यं शरीरनामा बलर्युतं सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमम्। ॐ अस्य श्री शनि स्तवराजस्य सिन्धोदीपर्षिः गायत्री छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे पाठे विनियोगः। शिरो मे भास्करिः पातु फालं छायासुतोऽवतु कोटराक्षो दृशो पातु सिकी कंठ निभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवृतकः पातु भुजो मे भयदोऽवतु शरीरमे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्ष्यामेतां पठे नित्यं शरीरनामा बलर्युतं सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। इति श्री शनि रक्षास्तवः सम्पूर्णम्।